शनिदेव भगवान की भक्तों, स्वागत है हमारे पंडित अनुकूल मिश्रा शास्त्री वीडियो में। आज शनिदेव का एक अद्भुत चमत्कारी मंत्र आप सबके सामने लेकर आए हैं, जिसको सुनने मात्र से आपकी अंतर्दृष्टि में इतना प्रभाव पड़ेगा कि आपने अपनी जिंदगी में कभी सोचा नहीं होगा। इतना धन का लाभ होगा। आज शनिवार के दिन इस मंत्र को जो भी व्यक्ति सुनता है उस पर शनि भगवान इतना कृपा कर देते हैं कि वो सातों जन्म तक शनि भगवान का कृपा बने रहता है। भक्तों, आइए ऐसा ही एक अनोखा मंत्र, दिव्य मंत्र है, जिसको मात्र 7 बार अगर आप ध्यान और श्रद्धा पूर्वक सुन लेते हैं तो आपकी सारी परेशानी का हल तुरंत मिलने लगेगा और धन की समस्या हमेशा हमेशा के लिए दूर हो जाएगी। यह साक्षात अद्भुत मंत्र है, मैं आपको गारंटी के साथ कहता हूँ तुरंत धन का लाभ होगा। आइए मंत्र का श्रवण कर लेते हैं। उससे पूर्व जय शनिदेव भगवान का मैंने जरूर लिख दीजिएगा। ॐ नीलां जनासभाभासं रविपुत्रं यमराजन छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। नीलां जनासमाभासं रविपुत्रं यमाराजान् छायामार्तदण्ड सम्भूतं तमानमामि शनैश्चरम्। नीलां जनासमाभासं रविपुत्रं यमराजन छायामार्तदण्ड सम्भूतं तं नमामि शनैश्चरम्। नीलां जनासमाभासं रविपुत्रं यमराजनं छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। नीलां जनसमाभासं रविपुत्रं यमराजन छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। नीलां जनासमाभासं रविपुत्रं यमराजन छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। नीलां जनासमाभासं रविपुत्रं यमराजन छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलां जनासभाभासं रविपुत्रं यमराजन छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। नीलां जनासमाभासं रविपुत्रं यमराजान् छायामार्तदण्ड सम्भूतं तमानमामि शनैश्चरम्। नीलां जनासमाभासं रविपुत्रं यमराजन छायामार्तदण्ड सम्भूतं तं नमामि शनैश्चरम्। नीलां जनासमाभासं रविपुत्रं यमराजनं छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। नीलां जनसमाभासं रविपुत्रं यमराजन छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। नीलां जनासमाभासं रविपुत्रं यमराजन छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमराजन छायामातदण्डसम्भूत तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमराजन छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमराजान् छायामार्तदण्ड सम्भूतं तमा नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमराजन छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमराजनं छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमराजन छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमराजन छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमराजन छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमराजन छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमराजान् छायामार्तदण्डसम्भूतं तमा नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमराजन छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमराजनं छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमराजन छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमराजन छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमराजन छायामार्तदण्डसम्भूतं तं नमामि शनैश्चरम्। तो अगर आपने वीडियो को पूरा लास्ट तक देख लिया होगा तो आप बिल्कुल परेशान ना हो। आप पर शनि भगवान कृपा जरूर करें। हर हर शनिदेव।